ॐ यत इन्द्र भयामहे ततो नो अभयं कृधे मखवञ्छग्दितवतन्न ऊतये विद्विषो विमृधो जहि स्वस्तिदा विषस्पतिर्वृत्रः विमृधो वशे वृषेन्द्रः पुर एतु न स्वस्तिदा अभयङ्करः स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु आपा आन्तमन्यस्त्रुपलप्रभर्माधुनिश्यमीवाञ्छरुमागुमृजीषि सोमो विश्वा आन्यतसावनानि नार्वागिन्द्रं प्रतिमानानि देभुः ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषेमतः सुरुचो वेन आवह स बुध्निया उपमा अस्य विष्ठा सतश्च योनिमसतश्च विवह स्योना पृथिविभवान्दृक्षरा निवेशने यच्छा नः शर्म सप्रथाः गन्धद्वारान्दुराधर्षां नित्यपुष्टाङ्करीषिणीम् ईश्वरीगुं सर्वभूतानान्तामिहोपह्वये श्रियं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु विष्णुमुखा वै देवाश्छन्दोभिरिमान् लोकाननपजय्यमभ्यजयन् महागुम् इन्द्रो वज्रबाहुः षोडशी शर्म यच्छतु स्वस्ति नो मघवाकरोतु हन्तु पाप्मानन्योऽस्मान्वेष्टि सोमानग्रस्वरणं कृणु हि ब्रह्मणस्पते कक्षीवन्तं य औषिजम् शरीरं यज्ञशमलं कुसीदं तस्मिन् छेदतु योऽस्मान्वेष्टि चरणं पवित्रं विततं पुराणं येन पूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन पूता अतिपाप्मानमरातिन्तरेम सजोषा इन्द्रसगणो मरुद्भिः सोमं पिबवृत्रहंशूरविद्वान् जहि शत्रुगुम्रपमृधो नुदस्वाथाभयं कृणुहि विश्वतो नः सुमित्रा न आप ओषधयः सन्तु दुर्मित्रास्तस्मै भूयासुर्योऽस्मान्द्वेष्टियञ्च वयं द्विष्मः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरशस्तस्य भाजयते हनः उशतेरिव मातरः तस्मा अरङ्गमामभूयस्य क्षयाय जिन्वथा आपो जनयथा जनः ॐ शान्ति शान्ति शान्तिः।